नमस्कारः। पंचांग फॉर 17th September 2025 बुधवारः प्रातः षड्वादने सप्तक्षणपर्यन्ते सूर्योदयः, सायं षड्वादने त्रयोदशक्षणपर्यन्ते सूर्यास्तः, कृष्णपक्षः और कृष्णपक्षे एकादशी रात्रौ एकादशवादने 40 क्षणपर्यन्तम् अनन्तरं द्वादशी तिथि। पुनर्वसु नक्षत्रं सायं षड्वादने 25 क्षणपर्यन्तम् अनन्तरं पुष्य नक्षत्रं। परिघयोगः रात्रौ 12वादने 55 क्षणपर्यन्तम् अनन्तरं शिवयोगः। भवकरणं प्रातः 11वादने 57 क्षणपर्यन्तम् अनन्तरं बालुवकरणं रात्रौ 11वादने 40 क्षणपर्यन्तम्। धन्यवादः।